श्रीबादरायण प्रपत्तिः विद्यावतां ज्ञानपरीक्षणे यत् स्थानं महाभागवतं पुराणं तन्निर्मितं येन महर्षिणा तं व्यासं दयालुं शरणं प्रपद्ये। यत्पादसेवां विधिशङ्करेन्द्राः देवास्तधान्ये बिलशन्ति नित्यं तं योगिभिः सन्ततयोगगम्यं व्यासं दयालुं शरणं प्रपद्ये। जितेन्द्रियाः सद्गुणशीलवन्तः लोकान् पुनानाः यदयश्चरन्ति तेषां सदानन्दकरं परेशं व्यासं दयालुं शरणं प्रपद्ये। यत्पादपङ्केरुहकेसराणां सौगन्धमुग्धाः ननु देवभृङ्गाः उद्गानशीलास्तमजं मुकुन्दं व्यासं दयालुं शरणं प्रपद्ये। यस्यस्मिदं चारुमनोहरं च भवोत्थतापत्रयनाशकारणं सदां जनानां सुखदं तमीशं व्यासं दयालुं शरणं प्रपद्ये। नित्योऽप्ययं सत्यवती कुमारः पाराशरः सर्वजगन्नियन्ता तपःफलं यद्यपि तापसश्च द्वैपायनं तं शरणं प्रपद्ये। यत्पादसेवा बहुपुण्यलभ्या पूजा जपेज्यादिभिरापनेया शान्तिप्रदा सन्ददमोददात्री द्वैपायनं तं शरणं प्रपद्ये। स्वयंभुवोऽप्युद्भवहेतुपद्मं दधारनाभाविधि पद्मनाभः छेदे पयोदावुरगेशतल्पे द्वैपायनं तं शरणं प्रपद्ये। आनन्दकल्याणगुणार्णवो यः सत्त्वादित्रैगुण्यविवर्जितश्च निराकृतिः सद्गुणविग्रहश्च द्वैपायनं तं शरणं प्रपद्ये। प्रपत्तिं वासुदेवस्य पठन् भक्त्या नरः सदा लभते सत्त्वसंशुद्धिं श्रीपदौ निर्मलामृतिम्। इति श्रीमत् सुधीन्द्रतीर्थकृता श्रीबादरायण प्रपत्तिः समाप्ता।